अमृत ब्रह्मणे चन्द्रमा मे मनसि स्थितः मनो हृदये हृदयमयि अहमृते अमृतब्रह्मणे दिशो मे श्रोत्रे श्रुतः श्रोत्रकं हृदये हृदयमयि अहमृते अमृतब्रह्मणे आपो मे नेत्रे श्रुतः नेतो हृदये हृदयमयि अहम् अमृतं ब्रह्मणे ईशानो मे मन्यो श्रुतः मन्योर्हृदये हृदयमयि अहमृते अमृतं ब्रह्मणे आत्मा मा आत्मने श्रुतः आत्मा हृदये हृदयमयि अहमृते अमृतं ब्रह्मणे पुनर्मात्मा पुनराजुरागादो वनः प्राणप्राणाकोदभागाद् वैश्वानरो अन्तस्तिष्ठत्वमृतश्च गोपायित्यथालिङ्गभङ्गानि समुद्याधेनं व्याहृत निर्माल्यं विसृज्या ततः कलशार्चनं कुर्यात्। कलशस्य मुखे विष्णुकण्ठे रत्नमध्यमान्त्रिता मूले तत्र सुरब्रह्मा मातृणात् पुराकुक्षौर्धागिरा सर्वे सप्तद्वीपा वसुन्धराग्वेदोरे सर्वेरसामवेदो सर्वे कलशामुदमात्रताः कलशे गन्धपुष्पाक्षता क्षिप्यास्तेनाच्छाद्य कलशे तथा पवित्रे वृणिच्छते लिङ्गेन वर्धया कलशे तथा येन ब्रह्मविगाहारभिद्राणागणकृतरा भवाजकं सर्वं विद्वा भूतान्याप प्राणावाप पजवापो नमाप मृतमाप स्मराणाप विराणाप स्मराणाप छन्दागुद्यापो ज्योतिगुद्याप सर्वदेवतापो भोर्भवत्परापो गङ्गे देवने देव गोदावरी सरस्वती नर्मदे सन्धकावेरी धनधे गुरायात् द्वारसज्योतिलिङ्गो वामहे कृत्वा देवताभिषेकार्थं दुर्दक्षयकारकः करसोदकेन देवमात्मानं सम्प्रोक्ष्य सद्यो जातं प्रपद्यामि आवाहयामि सद्यो जाताय देवान् समर्पयामि अमृताभिधानदेवं त्रापोन् समर्पयामि शुद्धाजमनं समर्पयामि मनान्मनाय नमः ताम्बूलं समर्पयामि। अघोरेभ्यो घोरेभ्यो घोरवर्णेभ्यः सर्वेभ्यः सर्वद्रवेभ्यः नमस्ते सर्वद्रवेभ्यः सर्वद्रवेभ्यः नमस्ते सर्वद्रवेभ्यः शिवपञ्चायतनसहिता द्वारसज्योतिलिङ्गो मामहे प्रत्वामने नमः आनन्दकर्पूरनीराजनं दर्शयामि नीराजनानन्तरं समर्पयामि। हर नमः पार्वतीपतये हर हर महादेव हर तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। सुवर्णदिव्यमन्त्रपुष्पं समर्पयामि। ईशानद्रविद्यानमैत्वरद्रभूतानां ब्रह्मादिविदः ब्रह्मणादिविदः ब्रह्मादिवमैत्रशराजिव प्रार्थनमस्कारां समर्पयामनेन सद्यो जातविधानेन ध्यान आवाहनादि षोडशोपचार पूजादि भगवान् सर्वात्मकः शिवपञ्चायतनसहित द्वारसज्योतिलिङ्गो मामहे प्रत्वामदेवतार्पणमस्तु। अर्क सम्पाकपन्नागनद्यामत्तरवादे बृहते करवेराण द्रोण पुष्पाणचार्जयेद। ओं भवाय देवाय नमः। ओं सर्वाय देवाय नमः। ओं ईशानाय देवाय नमः। ओं पशुपतये देवाय नमः। ओं रुद्राय देवाय नमः। ओं उग्राय देवाय नमः। ओं महतो देवाय नमः। ओं भवस्य देव सुपत्न्ये नमः। ओं सर्वस्य देव सुपत्न्ये नमः। ओं ईशानस्य देव सुपत्न्ये नमः। ओं पशुपतये देव सुपत्न्ये नमः। ओं रुद्रस्य देव सुपत्न्ये नमः। ओं उग्रस्य देव सुपत्न्ये नमः। भीमस्य देव सुपत्न्ये नमः। महतो देव सुपत्न्ये नमः। ओं भवं देवं तर्पयामि। ओं सर्वं देवं तर्पयामि। ओं ईशानं देवं तर्पयामि। ओं पशुपतिं देवं तर्पयामि। ओं रुद्रं देवं तर्पयामि। ओं उग्रं देवं तर्पयामि। ओं भीमं देवं तर्पयामि। ओं महन्तं देवं तर्पयामि। ओं भवस्य देव सुपत्न्ये तर्पयामि। ओं सर्वस्य देव सुपत्न्ये तर्पयामि। ओं ईशानस्य देव सुपत्न्ये तर्पयामि। ओं पशुपते देव सुपत्न्ये तर्पयामि। ओं रुद्रस्य देव सुपत्न्ये तर्पयामि। ओं उग्रस्य देव सुपत्न्ये तर्पयामि। ओं भीमस्य देव सुपत्न्ये तर्पयामि। महतो देव सुपत्न्ये तर्पयामि इति तर्पयित्वा घोरेभ्यः तत्पुरुषाय रुद्रगायत्रीं जपेत्। घोरेभ्यो घोरेभ्यो घोरगोत्रेभ्यः सर्वेभ्यः सर्वद्रवेभ्यः नमस्ते सर्वद्रवेभ्यः तत्पुरुषाय विद्महे महादेवाय नमः तन्नो प्रचोदयात्। घोरेभ्यो घोरेभ्यो घोरगोत्रेभ्यः आप्यायस्वदमय भवावाजस्तदङ्गधे देवपञ्चायतनसहित द्वारसज्योतिलिङ्गो मामहे प्रत्वामने नमः। क्षीरस्नानं समर्पयामि। आपोहिष्टामयो भवस्तानमूर्जे दधातना योमत्यपरमानसस्तस्य भाणीतनाहुतेरो मात्रः क्षीरारास्नेनान्तरं दधिक्रावर्ణ अकारणं चित्तानस्मद्वाचनः सुरभिनामुखाकरत्न आयोगं शतारिषदो अपोहिष्टामयो भवस्तानमूर्जे दधातना महेरणाजिक्रियायामत्यपरमानसस्तस्य भाणीतनाहुतेरो मात्रः मामवाणशिक्षया जन्मधाप जनयथा जनः दधिस्नानानन्तरं शुक्रमसुज्योतिरजदेवोदेवावृतवरात्मनात्वच्छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः अपोहिष्टामयो भवस्तानमूर्जे दधातना महेरणाजिक्रियायामत्यपरमानसस्तस्य भाणीतनः उशरीरमात्रः मामवाणशिक्षया जन्मलाभो जनेधानः मधुवासारताय प्रगृहीतास्तत्पात्रे ज्ञानस्य सोनोमृतसृप्ताभिभुजगामत्याभिज्ञामृतस्नानं समर्पयामि। मलापगृहस्नानं सिद्धमय मयज्जमय प्रीतमय कामज्जमय कामज्जमय दोमनसत्यमय भद्रञ्जमय त्रेणिजमय वज्ञजमय नसत्यमय भगत्यमय द्रविणजमय ताजमय धृतश्चमय विश्वञ्जमय महज्जमय संविज्जमय ज्ञात्रञ्जमय। हरिः ओं गणानां गणपतिं भवामहे ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पदानशृण्वन्नोतिभिः श्रीमहान् श्री महागणाधिपतये नमः। श्रीगुरुभ्यो नमः। हरिः ओं प्रणो देवी सरस्वती नमो भगवते। नमस्ते रुद्राय ओम नम नमस्ते रुद्रमन्यवाय नमो नमो रोहिताय सपदये वृक्षाणामदये नमो नमो मन्त्रिणे वाणिजाय गच्छाणामदये नमो नमो भवन्तरे वानवस्कृताय वृद्धेनामदये नमो नमो उच्चैर्घोराजाक्रन्दे देवतेनामदये नमो नमः कृष्णवेदालधामदये सत्त्वनामदये नमः अच्छभ्यो विदधद्भ्यो नमो नमः अस्यभ्यो विद्यद्भ्यो नमो नमः अजिरेभ्यो जयानभ्यो नमो नमः भवद्भ्यो जाग्रद्भ्यो नमो नमः चित्रभ्यो दावद्भ्यो नमो नमः सभाभ्यो स्वभावद्भ्यो नमो नमः स्वभ्यो स्वभ्यो नमः प्रणो देवी तरस्पदेवाजय भैर्वाजने वदे धीनाम वित्रियवदो प्रणो देवी तरस्पदेवाजय भैर्वाजने वदे धीनाम वित्रियवदो नमः व्याधनेभ्यो विद्यते भगद्भ्यद्वार्वार्वार्देभ्यद्वार्वार्वार्देभ्य नमो नीलग्रीवाय चन्द्रगण्ठाय नमः कवर्चने जव्युक्तकेदाय नमः हतनाय मुलया प्रणो देवी सरस्वदेव नाम वित्रियवदो विकटदविदाय नमस्ते सुभगवः न्यास्ते सहस्रगो यातयोन्यवत्मन्यो वन्ददाः प्रणो देवी सरस्वदेवाय भैर्वाजने वदे नाम वित्रियवदो प्रणो देवी सहस्रयोजने वधन्वान् नमदे प्रणो देवी सरस्वदेवाय भैर्वाजने वदे नाम वित्रियवदो प्रणो देवी सरस्वदेवाय भैर्वाजने वदे नाम वित्रियवदो नीलग्रीवाय चन्द्रगण्ठाय नमदे प्रणो देवी सरस्वदेवान् नमदे प्रणो देवी सरस्वदे धीनामा वित्रियवदो प्रणो देवी सरस्वदेवाय भैर्वाजने वदे धीनामा वित्रियवराजयन्तशक्नाद्य प्रदेजयन्तु नमस्ते नामयन्तुरानन्दुत्वाच्चनाद्व्यर्थं प्रणो देवी सरस्वदेवाय भैर्वाजने वदे धीनामा वित्रियवदो ओं शान्तित्यान्तित्यान्ति मेधा देवी दुर्मानानागात् विश्वादे भद्राजुमनस्यमानात्मया दुष्टानुतमानादुरुक्तान् पुरहत्वदेवदुधे सुवीराः त्वया दुष्टाशिर्भवति देवि त्वया ब्रह्मा गतस्त्रीरतत्वया त्वया दुष्टश्चक्रमन्ददेव ददानो ददत्वद्रविणो न मेधे मेधां ऐन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अस्मिना उभावदत्तां पुष्करस्रजा अप्सरासु जया मेधा गन्धर्वेषु रियन्मनः दैवी मेधा सरस्वती तामा मेधा सुरभेर्जुषतां स्वाहा आमा मेधा हिरण्यवर्णा जगदेजगम्या भूत्यस्पदे बलिधा बिम्बमाना सामा मेधा सुप्रतीका दुषन्तां मणिमेधा मणिप्रजामणिक्तिस्तेजो दधातु मणिमेधा मणिप्रजामयीन्द्र इन्द्रियं दधातु मणिमेधा मणिप्रजा। वाच्यमे मनस्तमे दक्षिणमे द्रोहकञ्चमे लक्ष्यमे बलञ्चमे औजत्यमे दहत्यमे आयुष्यमे जराजमे आत्माजमे तनोत्तमे कर्मजमे परमजमे ज्ञानजमे स्थानजमे वरोगोजमे श्रीराञ्जमे धीष्यञ्जमे आधिपत्यमत्यमे महत्यमे संवित्यमे ज्ञात्रत्यमे धूत्यमे प्रदूत्यमे तीर्थमे रयश्चवा जीवादुच्चमे दीर्घायुपञ्चमे नवत्रञ्चमे भजञ्चमे सुगञ्चमे जगरञ्चमे दूटाचमे सुधनञ्चमे ऊर्चमे सूरदाचमे बलश्चमे रसश्चमे कृतञ्चमे मृदमे दिग्धचमे जुबेरचमे गृहचमे वृक्षचमे जैत्रञ्चमे पुष्टञ्चमे पुष्टिचमे भुजमे महादेवा अवन्तु सौभाग्ये पितराणो वदन्तो ओं शान्ति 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 एतन्नावादपवदामातरस्मात् सूर्यः आहार संभवन्तरचकुराचर प्रतिधीयतां समुचानाव्युच्छति समाहृत्य विरेग्ना शिवान तन्नमा भवन्तु श्रेयासनत्रिमा देव्योपसन्दृशे इदा देवात्वा समत्वा सुमन्तो भूडात्ममावास्तो अस्महे वास्तसभो याद्यो आक्रान्ते क्षयन्त वयं कृष्णः प्रतिष्ठाज प्राणायाम ग्रन्थरसरुद्रोमाविशान्तकः शिवाय नमः ओम महेश्वराय नमः ओम संभवे नमः ओम पिनाकिने नमः ओम सिद्धशेखराय नमः ओम वामदेवाय नमः ओम विरूपाक्षाय नमः ओम कपर्दने नमः ओम नीललोहिताय नमः ओम शंकराय नमः ओम शूलपाणिये नमः ओम खट्वांगिने नमः ओम विष्णुवल्लभाय नमः ओम श्रीविष्टाय नमः ओम अंबिकानाथाय नमः ओम श्रीकंठाय नमः ओम भक्तवत्सलाय नमः ओम भवाय नमः ओम शर्वाय नमः ओम त्रिलोकेशाय नमः ओम श्रीकंठाय नमः ओम शिवाप्रियाय नमः ओम उग्राय नमः ओम कपालने नमः ओम कामरये नमः ओम सर्वाय नमः ओम ईशानाय नमः ओम वसुदेवाय नमः ओम रुद्राय नमः ओम उग्राय नमः ओम भीमाय नमः ओम महातो देवाय नमः धूपमाघ्रापयामि बलप्रमथनाय नमः दीपं दर्शयामि सर्वभूतदमनाय नमः नैवेद्यं ओम भूर्भुवस्वः अघोरेभ्यो घोरेभ्यो घोरेभ्यो घोरघोरेभ्यः सर्वेभ्यः सर्वेभ्यः नमस्ते सर्वमेभ्यः श्री शिवपञ्चायतनसहित उमा महेश्वर स्वामिने नमः आनन्दकर्पूर नीराजनं दर्शयामि नीराजनानन्तरं शुद्धाचमनीयं समर्पयामि। हर नमः पार्वतीपतये हर हर महादेव हर। त्वं विष्णुत्वं ब्रह्मत्वं प्रजापतेः त्वं तदा भवद्योतेरसोमृतं ब्रह्म भवद्भवद्वरां यत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। गौरेव वाजरडान अपहरते एकदैव यजमान आयुस्तेजो दधाति छत्रसामराजवान् ज्योतिः सर्वस्तपस्त राजोपचार शक्त्योपचार भक्त्योपचार पूजां समर्पयामि। यस्य स्मृत्यादिनावां विदवः पूजा क्रियादिदोर्यत्र मध्यमाभ्यां नमः महेश्वराय निरूढवसन्दात्मनामाभ्यां नमः मध्यमाय ज्योतिष्ठात्मने कृत्तिकाभ्यां नमः समुद्राय सर्वकृत्वात्मने कर्तृकर्मष्टाभ्यां नमः नमः शम्भवेदात्मनात्मने हृदयाय महामयो भवेदात्मने सर्वमात्मने हृदयत्वा हनुमत्शङ्कराय जाग्रवाक्यात्मने शिखाय वषुणमहेश्वराय निरूढवसन्दात्मने गवजाय हनुमत्यवाचाय ज्योतिष्ठात्मने नेत्रत्रयाय भूषणसमुद्राय सर्वकृत्वात्मनात्राय वडो सुवर्भवर्भोरत्रिकुमाकः ध्यानं शान्तं पद्मासनस्थं शशधरमगणं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं भरतमुभयं दक्षभागे वहन्तं नागं वासिन्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् स्वाहा। श्रीरुद्राय तन्नमः अवोपस्फुरित्या द्रव्यामपस्तीर्या सर्वध्या सर्वदायाभिघाया प्रणो देवी सरस्वदेवाय भर्वाजने वदेते नाम मित्रियवतो नमस्तेस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकात्रिकाग्निकालाय कालाग्ने रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय राजवाय श्रीमन्महादेवाय नमः प्रणो देवी सरस्वदेवाय भर्वाजने वदेते नाम मित्रियवतो स्वाहा। सरस्वती पाशुपत अधिष्ठान श्रीरुद्राय इमानि नमः अवोपस्फुरित्या द्रव्यामपस्तीर्या सर्वध्या सर्वदायाभिघार्या ओम ह्रीं ह्रीं क्लीं चामुण्डाय विच्चे स्वाहा। भास्कराय विद्महे महज्ज्योतिकराय धीमहि तन्नो आदित्य प्रचोदयात् स्वाहा। सूर्यनारायणाय नमः द्रव्यामपस्तीर्या सर्वध्या सर्वदायाभिघार्या ओम ओम नमो नारायणाय स्वाहा। नारायणाय तन्म मम दद्यामवत्तीर्या सर्वध्या सर्वदायाभिधार्य ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। विष्णवे परमात्मना इदं मम द्रव्यामवस्तीर्या सर्वध्या सर्वदाया सर्वदायाभिधार्य ॐ आदित्याय स्वाहा। लक्ष्मी गणपतये नमः। ॐ क्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनमे समानयित्वा स्वाहा। लक्ष्मी गणपतये नमः। ॐ क्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनमे लक्ष्मी गणपतये नमः। ॐ क्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनमे समानयित्वा स्वाहा। लक्ष्मी गणपतये नमः। ॐ क्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनमे समानयित्वा स्वाहा। लक्ष्मी गणपतये नमः। ॐ क्रीं ह्रीं क्लीं ग्लौं गणपतये सर्वजनमे समानयित्वा स्वाहा। लक्ष्मी गणपतये नमः। ॐ क्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनमे समानयित्वा स्वाहा। लक्ष्मी गणपतये नमः। ॐ क्रीं गणपतये नमः। भूस्वाहा वायवै नमः स्वाहा। सूर्यादमायदस्य कर्मणार्वग्विष्टकं सम्यापो हिया बहिः प्रथया आगार समिदो प्रहरदे अस्मिन् अमुक होमाख्ये कर्मणे अविज्ञातादि प्रहर अग्नये सप्तवतैदं नमः। पूर्णाहुदोत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथोऽयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठते आज्येन जुहोति योवाज्यन्ते योगसोद्धाराते सेवास्मेते जोपनिन्धे लोकामानैव सोद्धारकामानैवावरुन्धे हिमावर्धन्तु वाङ्ग्रः जुम्नैर्वाये विरागतं राज्ञे विराज्ञे सम्राज्ञे स्वराज्ञे अग्निस्सोमो बृहस्पते विश्वेदेवा भुवनस्य गोपाते सर्वे सङ्गत्या इदं मे प्रावतावजावैकुस्यां भोर्भुवस्सु स्वाहा। सोमस्वजावणसमेत्याय मो राजा यज्ञवधर्मार्जयं तां समुद्रं अप्रहिणामि त्वां व्यानवगच्छाच्छिद्रभृजया भूयात् महापराजयमत्पया अञ्जलो కార్తీక మాసం పురస్కరించుకొని ఈరోజు ఐదవ రోజుగా భక్తుల యొక్క గోత్రనామములతోటి ద్రాక్షరసంతో స్వామివారి విశేషంగా సరస్వతి పిల్లల యొక్క చదువులు అలాగే పరీక్ష ఉత్తీర్ణత జరగాలని సకల విద్యాభివృద్ధిగా ఉండాలని చెప్పి ఈ శివ పంచాయతన సహిత ద్వారస జ్యోతిర్లింగాలకి ఈరోజు ద్రాక్షరసంతో సరస్వతి పాశుపత రుద్రాభిషేక కార్యక్రమం జరిగింది. లోక కళ్యాణార్థం జరిగేటువంటి ఈ ద్వారస జ్యోతిర్లింగ స్వామికి ఈ రోజుకి ఐదో రోజుగా భక్తుల యొక్క గోత్రనామములతో చక్కగా అభిషేక కార్యక్రమం పూర్తయింది.